विश्वकर्मादिशाम् विश्वकर्मेति विश्वकर्मा दिशाम् पतिः पतिः सः स नः नः पशून् पातु पातु सः सोऽस्मान् पातु पातु तस्मै नमः नमः प्रजापतिः प्रजापतिरुद्रः प्रजापतिरिति प्रजापतिः रुद्रो वरुणः वरुणोऽग्निः दिशाम् पतिः पतिः सः स नः नः पशून् पातु पातु सः सोऽस्मान् पातु पातु तस्मै नमः नम एता वै देवता एतेषाम् पशूनामधिपतयः अधिपतयस्ताभ्यः अधिपतय इत्यधिपतयः ताभ्यो वै एष आवृष्ट्यते यः पशुशीरुषाण्युपदधाति पशुशीरुषाणीति पशुशीरुषाणि उपदधाति हिरण्येष्टकाः उपदधातीत्युपदधाति हिरण्येष्टका हिरण्येष्टका इति हिरण्या इष्टकाः उपदधाति एताभ्य एव देवताभ्यो नमः नमस्करोति ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्त्यग्नौ ग्राम्यान् पशून् प्रदधाति शुचारण्यान् अर्पयति किं तत उच्छिगुंषतीति इति यद्हिरण्येष्टका उपदधाति हिरण्येष्टका इति हिरण्या इष्टकाः उपदधात्यमृतम् उपदधातीत्युपदधाति अमृतम् वै हिरण्यमृतेन अमृतेनैव एव ग्राम्येभ्यः पशुभ्यो भेषजम् पशुभ्य इति पशुभ्यः भेषजम् करोति नैनानु एनानु हिनस्ति प्राणो वै प्राण इति प्राणः वै प्रथमा स्वयमातृर्ना व्यानः स्वयमातृर्नेति स्वयम् आतृर्ना व्यानो द्वितीया व्यान इति वीअनः द्वितीयापानः अपानस्तृतीया अपान इत्यपानः तृतीयानो अनुप्राण्याद्
प्रथमा स्वयमातृन्नामुपधाय स्वयमातृन्नामिति स्वयम् आतृन्नाम् उपधाय प्राणेन उपधायेत्युपाधाय प्राणेनैव प्राणेनेति प्राणेन एव प्राणम् प्राणकोशम् प्राणमिति प्राणम् समर्थयति अर्थयति व्यन्यात् द्वितीयामुपधाय उपधाय ज्ञानेन उपधायेत्युपाधाय ज्ञानेनैव ज्ञानेनेति अनेन एव ज्ञानम् ज्ञानकोशम् ज्ञानमिति अनम् समर्थयति अर्थयत्यपान्यात् अन्यात् तृतीयामुपधाय उपधाय पानेन उपधायेत्युपाधाय अपानेनैव अपानेनेत्युपानेन एव अपानम् अपानकोशम् अपानमित्यपानम् समर्थयति अर्थयत्यथो अथो प्राणैः अथो इत्यथो प्राणैरेव प्राणैरिति प्राणैः एवैनम् कोशम् समिन्धे इन्धे भोः भोर्भुवः भुवः सुवः सुवरिति इति स्वयमातृन्नाः स्वयमातृन्ना उपा स्वयमातृन्ना इति स्वयम् आतृन्नाः उपदधाति दधाति इमे वै लोकाः स्वयमातृन्नाः स्वयमातृन्ना एताभिः स्वयमातृन्ना इति स्वयम् आतृन्नाः एताभिः खलु वै याहुतीभिः प्रजापतिः याहुतीभिरिदिव्याहुतीभिः प्रजापतिः प्रजापतिरिति प्रजापतिः प्राजायत अजायत यदेताभिः एताभिर्व्याहुतीभिः याहुतीभिः स्वयमातृन्नाः याहुतीभिरिदिव्याहुतीभिः स्वयमातृन्ना उपदधाति स्वयमातृन्ना इति स्वयम् आतृन्नाः उपदधातीमान् उपदधातीत्युपदधाति इमानेव एव लोकानुपधाय उपधायैषु उपधायेत्युपधाय येषु लोकेष्वधि प्रजायते जायते प्राणाय व्यानाय प्राणायेति प्राणाय व्यानाय पानाय व्यानायेति अनाय अपानाय वाचे अपानायेत्यपानाय वाचे त्वा चक्षुषे त्वातया देवतयाङ्गिरस्वद्ध्रुवा सीधाग्निना वै देवाः सुवर्गम् सुवर्गमिति सुवहागम् लोकमजिगागोसन्तेन पतितुम् मा अशक्नुवन्ते एताश्चतस्रः स्वयमातृन्नाः अपश्यन् स्वयमातृन्ना इति स्वयम् आतृन्नाः अपश्यन्ताः ता उपादधत अदधत तेन सर्वतश्चक्षुषा सुवर्गम्
सर्वतश्चक्षुषेति सर्वतः चक्षुषा सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकमायन् आयनयत् यच्चतस्रः चतस्रस्वयमातृण्णाः स्वयमातृण्णा दिक्षु स्वयमातृण्णा इति स्वयम् आतृण्णाः दिक्षोपदधाति उपदधाति सर्वतश्चक्षुषा उपदधातीत्युपदधाति सर्वतश्चक्षुषैव सर्वतश्चक्षुषेति सर्वतः चक्षुषा एव तत् तदग्निना अग्निना यजमानः यजमानः सुवर्गम् सुवर्गम् लोकम् सुवर्गमिति सुवहागम् लोकमेति एतीत्येति अग्ना आयाहि याहि वीतये वीतय इति इत्याह आहापदा अपदैव एवैनम् एनमग्निम् अग्निम् धोतम् धोतम् वृणीमहे वृणीमः इति इत्याह आह होत्वा होत्वैव एवैनम् एनम् वृणीते वृणीते अग्निराग्निः अग्निः समिध्यते इध्यत इति इत्याह आहसम् समिन्धे इन्ध एव एवैनम् एनमग्निः अग्निर्वृत्राणि वृत्राणि जङ्घनतु जङ्घनदिति इत्याह आह समिद्धे समिद्ध एव समिद्ध इति संयुद्धे एवास्मिन् अस्मिन्निन्द्रियम् इन्द्रियम् दधाति दधात्यग्नेः अग्नेः स्तोमम् स्तोमम् मनामहे मनामः इति इत्याह आह मनुते मनुत एव एवैनम् एनमेतानि एतानि वै मा अह्नागो रूपाणि रूपाण्यन्वहम् अन्वहमेव अन्वहमित्यनो अहम् एवैनम् एनम् चिनुते चिनुते वा अवाह्नाम् अह्नागो रूपाणि रूपाणि रुन्धे रुन्धे ब्रह्मवादिनः ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति कस्मात् कस्मात् सत्यात् यातयाम्नीः यातयाम्नीरन्याः यातयाम्नीरिति यातायाम्नीः अन्या इष्टकाः इष्टका अयातयाम्नि अयातयाम्नि लोकम् वृणा अयातयाम्नेत्ययातायाम्नि लोकम् वृणेति लोकम् वृणेति लोकम् वृणा इत्येन्द्राग्नि ऐन्द्राग्निः ऐन्द्राग्नित्येन्द्र अग्नि बृहस्पत्या बृहस्पत्येति इति ब्रूयात् ब्रूयादिन्द्राग्नि इन्द्राग्नि च इन्द्राग्नि इन्द्र अग्नि च हि देवानाम् देवानाम् बृहस्पतिः बृहस्पतिश्च छायातयामानः अयातयामानोऽनुचरवति अयातयामान इत्ययातायामानः अनुचरवती भवति अनुचरवतीत्यनुचरवति भवत्यजामित्वाय अजामित्वाय विष्टुभा अजामित्वायेत्यजामित्वाय अनुष्टुभानु अनुष्टुभेत्यनोस्तुभा अनुचरति चरत्यात्मा आत्मा वै वै लोकम् वृणा प्राणः लोकम् वृणेति
अनुष्टुप्तस्मात् अनुष्टुभित्यनोऽस्तु तस्मात् प्राणः प्राणः सर्वाणि प्राण इति प्राणः सर्वाण्यङ्गानि अङ्गान्यनो अनुचरति चरति ताः तारस्य अस्य सूददोहसः सूददोहस इति सूददोहस इति सूददोहसः इत्याह आह तस्मात् तस्मात् परुषि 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 रसः परुषि परुषेति परुषि परुषि रसः सोमम् सोमग्ः श्रीणन्ति श्रीणन्ति पृष्णयः पृष्णय इति इत्याह आहान्नम् अन्नम् वै वै पृष्णे पृष्ण्यन्नम् अन्नमेव एवा वा अवरुन्धे रुन्धे अर्कः अर्को वै वा अग्निः अग्निरर्कः अर्कोऽन्नम् अन्नमन्नम् अन्नमेव एवा वा अवरुन्धे रुन्धे जन्मन् जन्मन् देवानाम् देवानाम् विषः विषस्त्रिषु त्रिष्वा आरोचने रोचने दिवः दिव इति इत्याह आहेमा इमानेव एवास्मै अस्मै लोकान् लोकान् ज्योतिष्मतः ज्योतिष्मतः करोति करोति यः यो वै वा इष्टकानाम् इष्टकानाम् प्रतिष्ठाम् वेद प्रतिष्ठामिति प्रतिष्ठाम् वेद प्रत्येव एव तिष्ठति तिष्ठति तया तया देवतया देवतयाङ्गिरस्वद् अङ्गिरस्वद्ध्रुवा ध्रुवा सीला सीदेति इत्याह आहैषा एषा वै वा इष्टकानाम् इष्टकानाम् प्रतिष्ठायः प्रतिष्ठेति प्रतिष्ठा य एवम् वेद वेद प्रत्येव एव तिष्ठति तिष्ठतीति तिष्ठति स्वर्गाय वै स्वर्गायेति सुवहागाय वा एषः एष लोकाय लोकाय चीयते चीयते यत् यदग्निः अग्निर्वज्रः वज्र एकादशिनी एकादशिनी यत् यदग्नौ अग्नावेकादशिनीम् एकादशिनीम् मिनुयात् मिनुयात् वज्रेण वज्रेणैनम् एव गो सुवर्गात् सुवर्गाल्लोकात् सुवर्गादिति सुवहागात् लोकादन्तः अन्तर्दध्यात् दध्याद्यत् यन्न न विनुयात् विनुयात् स्वरुभिः स्वरुभिः पशून् स्वरुभिरिति स्वरुभिः पशून् व्यर्थयेत् अर्थयेदेकयोपम् एकयोपम् विनोति एकयोपमिति एकयोपम् विनोति नैनम् एवम् वज्रेण वज्रेण सुवर्गात् सुवर्गाल्लोकात् सुवर्गादिति सुवहागात् लोकादन्तर्दधाति अन्तर्दधाति अन्तर्दधातीत्यन्तः दधाति न स्वरुभिः स्वरुभिः पशून् स्वरुभिरिति स्वरुभिः पशून् व्यर्थयति अर्थयति वै वा एषः एष इन्द्रियेण इन्द्रियेण वीर्येण वीर्येण अर्ध्यते यः योऽग्निम् अग्निम् छिन्वन्नभिक्रामति
अधिक्रामत्येन्द्रिया अधिक्रामतेत्यधिक्रामति ऐन्द्रियश्च अचाक्रमणम् आक्रमणम् प्रति आक्रमणमित्याक्रमणम् प्रतीष्टकाम् उपदध्यान्ना इन्द्रियेण इन्द्रियेण वीर्येण वीर्येण युध्यते युध्यते रुद्रः रुद्रो वै वा एषः एष यत् यदग्निः अग्निस्तस्य तस्य तिस्रः तिस्रः शरव्याः प्रतीची प्रतीची तिरश्ची तिरस्यनूची अनूचीताभ्यः ताभ्यो वै वा एषः एषः आवृष्यते वृष्यते यः अग्निम् छिनते छिनतेऽग्निम् अग्निम् छित्त्वा छित्त्वा तिसृधन्वमयाचितम् तिसृधन्वमिति तिसृधन्वम् अयाचितम् ब्राह्मणाय दद्यात् ताभ्य एव नमः नमस्करोति करोत्यथो अथो ताभ्यः अथो इत्यथो ताभ्य आत्मानम् निष्क्रीणाति क्रीणाति यत्ते ते रुद्र पुरोधनुः धनुस्तद् तद्वातः वातो अनुवातु वातु ते तस्मै ते रुद्र संवत्सरेण नमः संवत्सरेणेति संवत्सरेण नमस्करोमि करोमि यत्ते ते रुद्र दक्षिणाधनुः धनुस्तद् तद्वातः वातो अनुवातु वातु ते तस्मै ते रुद्र परिवत्सरेण नमः परिवत्सरेणेति परिवत्सरेण नमस्करोमि करोमि यत्ते ते रुद्र पश्चाद्धनुः धनुस्तद् तद्वातः वातो अनुवातु वातु ते तस्मै ते रुद्रेवावत्सरेण नमः नमस्करोमि करोमि यत्ते ते उत्तराद्धनुः उत्तरादित्यतु धनुस्तद् तद्वातः वातो अनुवातु वातु ते तस्मै ते रुद्रेदुवत्सरेण नमः इदुवत्सरेणेतीदु वत्सरेण नमस्करोमि करोमि यत्ते ते रुद्रोपरि धनुः धनुस्तद् तद्वातः वातो अनुवातु वातु ते तस्मै ते रुद्रवत्सरेण नमः नमस्करोमि करोमि रुद्रो वै वा एषः एष यदग्निः अग्निः सः स यथा व्याघ्रः क्रुद्धस्तिष्ठति तिष्ठत्येवम् वै वा एषः एतर्हि सञ्चितम्
सञ्चितमेतैः सञ्चितमिति सञ्चितम् उपतिष्ठते तिष्ठते नमस्कारैः नमस्कारैरेव नमस्कारैरिति नमः कारैः एवैनम् एनको शमयति शमयति ये अग्नयः पुरीष्याः पुरीष्याः प्रविष्टाः पृथिवीम् प्रविष्टा इति प्राविष्टाः पृथिवीमनो अन्वित्यनो येषाम् त्वम् तमसि अस्युत्तमः उत्तमः उत्तम इत्युदोत्तमः प्रणः ओ जीवातवे सुवा सुवेति सुवा आबन्त्वा त्वाग्ने अग्ने मनसा मनसापम् आबन्त्वा त्वाग्ने अग्ने तपसा तपसापम् आबन्त्वा त्वाग्ने अग्ने दीक्षया दीक्षयापम् आबन्त्वा त्वाग्ने अग्ने उपसद्भिरापम् उपसद्भिरित्युपसतोभिः आबन्त्वा त्वाग्ने अग्ने सुत्ययापम् आबन्त्वा त्वाग्ने अग्ने दक्षिणाभिरापम् आबन्त्वा त्वाग्ने अग्ने अवभृथेनापम् अवभृथेनेत्यवभृथेन आबन्त्वा त्वाग्ने अग्ने वशयापम् आबन्त्वा त्वाग्ने अग्ने स्वगाकारेणेति स्वगाकारेण इत्याह आहैषा एषा वै अग्नेः अग्नेराप्तिः आप्तिस्तया तयैव एवैनम् एनमाप्नोति आप्नोतीत्याप्नोति गायत्रेण पुरस्तादुपतिष्ठते तिष्ठते प्राणम् प्राणमेव प्राणमिति प्राणम् अस्मिन् दधाति बृहद्रथन्तराभ्याम् पक्षौ बृहद्रथन्तराभ्यामिति बृहद्रथन्तराभ्याम् पक्षाभोजः ओज अस्मिन् दधाति अदुस्थायज्ञायज्ञेन पुच्छमृतुषु अदुष्वेव एव प्रतिष्ठति पृष्ठैरुपतिष्ठते तिष्ठते तेजः तेजो वै पृष्ठानि तेजः तेज अस्मिन् दधाति प्रजापतिरग्निम् प्रजापतिरिति प्रजापतिः अग्निमसृजत सः सोऽस्मात् सृष्टः पराणैव ऐतम् वारवन्तीयेन वारयत वारवन्तीयेनेति वारवन्तीयेन अवारयत तद्वारवन्तीयस्य वारवन्तीयत्वम् वारवन्तीयस्येति वारवन्तीयस्य वारवन्तीयत्वयुष्यैतेन वारवन्तीयत्वमिति वारवन्तीयत्वम् श्यैतेन श्येति अकुरुत तच्छैतस्य शैतत्वम्
शैतत्वं यत् शैतत्वमिति शैतात्वं यत्सारवन्तीयेन वारवन्तीयेनोपतिष्ठते वारवन्तीयेनेति वारवन्तीयेन उपतिष्ठते वारयते उपतिष्ठत इत्युपतिष्ठते वारयत एवैनम् येन दुष्यैतेन शैतेन श्येति श्येति कुरुते कुरुते प्रजापतेर्हृदयेन प्रजापतेर्हृदयेनाभिपक्षम् अभिपक्षम् प्रति अभिपक्षमित्यभिपक्षम् उपतिष्ठते तिष्ठते प्रेमाणम् प्रेमाणमेव एवास्य अस्य गच्छति गच्छति प्राच्या दिशा दिशा साधयामि साधयामि गायत्रेण गायत्रेण छन्दसा छन्दसाग्निना अग्निना देवतया देवतयाग्नेः अग्नेः शीर्ष्णा शीर्ष्णाग्नेः अग्नेः शिरः शिर उपदधामि दधामि दक्षिणया दक्षिणया त्वा दिशा दिशा साधयामि साधयामि त्रैष्टुभेन त्रैष्टुभेन छन्दसा छन्दसेन्द्रेण इन्द्रेण देवतया देवतयाग्नेः अग्नेः पक्षेण पक्षेणाग्नेः अग्नेः पक्षम् उपदधामि दधामि प्रतीच्या प्रतीच्या त्वा दिशा दिशा साधयामि साधयामि जागतेन जागतेन छन्दसा छन्दसा सवित्रा सवित्रा देवतया देवतयाग्नेः अग्नेः पुच्छेन पुच्छेनाग्नेः अग्नेः पुच्छम् उपदधामि दधाम्युदीच्य उदीच्य त्वा दिशा दिशा साधयामि साधयाम्यानुष्टुभेन आनुष्टुभेन छन्दसा आनुष्टुभेनेत्यानुष्टुभेन छन्दसा वित्रावरुणाभ्याम् वित्रावरुणाभ्याम् देवतया मित्रावरुणाभ्यामिति मित्रावरुणाभ्याम् देवतयाग्नेः अग्नेः पक्षेण पक्षेणाग्नेः अग्नेः पक्षम् उपदधामि दधाम्योर्ध्वया ऊर्ध्वया त्वा दिशा दिशा साधयामि साधयामि पाण्डेन पाण्डेन छन्दसा छन्दसा बृहस्पतिना बृहस्पतिना देवतया देवतयाग्नेः अग्नेः पृष्ठेन पृष्ठेनाग्नेः अग्नेः पृष्ठम् उपदधामि दधामि यः यो वै वा अपात्मानमग्निम् अपात्मानमित्यपात्मानम् अग्निम् शिनुते शिनुते पात्मा अपात्मामुष्मिन् अपात्मेत्यपात्मा अमुष्मिल्लोके लोके भवति भवति यः सात्मानम् सात्मानम् शिनुते सात्मानमिति सा आत्मानम् शिनुते सात्मा सात्मामुष्मिन् सात्मेति सा आत्मा अमुष्मिल्लोके लोके भवति भवत्यात्मेष्टकाः आत्मेष्टका आत्मेष्टका इत्यात्मा इष्टकाः उपदधाति दधात्येषः एष वै वा अग्नेः अग्नेरात्मा
आत्मेति सा आत्मानम् एवाग्निम् अग्निम् चिरुते चिरुते सात्मा सात्मामुष्मिन् सात्मेति सा आत्मा अमुष्मिल्लोके लोके भवति भवति यः य एवम् वेद वेदेति वेद अग्न उदधे उदधेया उदध इत्युदाधे याते तैषुः इषुर्युवा युवा नाम नामतया तया नः नो मृडा मृडतस्याः तस्यास्ते ते नमः नमस्तस्याः तस्यास्ते त उपजीवन्तः जीवन्तो भूयास्माग्ने अग्ने रुद्रगह्य गह्य किगूशिलवन्या वन्यया याते कैषुः इषुर्युवा युवा नाम नामतया तया नः नो मृडा मृडतस्याः तस्यास्ते ते नमः नमस्तस्याः तस्यास्ते त उपजीवन्तः जीवन्तो भूयास्म पञ्च वै वा एते अग्नयः अग्नयो यच्चितयः चितय उदधिः उदधिरेव उदधिरित्